त्रयहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्धूरमूर्तिम् योगेन्द्राब्रह्मरन्ध्रे सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। ओम श्री लक्ष्मी नारायणाभ्यां नमः। ओम उमा महेश्वराभ्यां नमः। ओम वाणी हिरण्यगर्भाभ्यां नमः। ओम शची पुरंदराभ्यां नमः। ओम इंद्रादिष्ट दिक्पालक देवताभ्यो नमः। ओम अरुंधति वशिष्ठाभ्यां नमः। ओम सीतारामाभ्यां नमः। ओम माता पितृभ्यां नमः। ओम अग्नये नमः। ओम सर्वेभ्यो महाजनेभ्यो नमः। ओम गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ओम शुक्लां भद्रं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते। अभीप्सितार्थसिद्ध्यर्थं पूजितव्यः सूरैरपि सर्वविघ्नच्छिदे तस्मै गणाधिपतये नमः। घंटगुट्टंडी आगमार्थान्तु देवानां गमनार्थान्तु रक्षसां कुरु घंटारावं तत्र देवताह्वनलाञ्छनं बोधिप ब्रह्मरूपेण सर्वेषां हृदि संस्थिता गुरु घंटारावं तत्र देवताह्वनलाञ्छनं बोधिप ब्रह्मरूपेण सर्वेषां हृदि संस्थिता अतस्यां स्थापयामि यदमग्दज्ञानमुपाकुरु। ओम केशवाय स्वाहा। ओम नारायणाय स्वाहा। ओम माधवाय स्वाहा। ఇక నాలుగోసారి కింది కనాలి. ఓం గోవిందాయ నమః. ఓం మంగళం ఓంకార మంగళం ఓం నామా శివాయ మంగళం శంభో శివ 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 నారాయణ నారాయణ నారాయణ